ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। प्रतीपभूपैरिव किं ततोऽभिया प्रतीपभू भूपैर् भूपैरिव प्रतीपभूपैरिव किं ततोभिया प्रतीपभूपैरिव किं ततोभिया विरुद्धधर्मैरपि भेतृतोज्झिता विरुद्ध विरुद्धधर्मैरपि भेत् भेतृतो भेतृतोज्झिता विरुद्धधर्मैरपि भेतृतो झिता अमित्रजिन्मित्रजिदोजसा सह आमित्रजिन् भित्रा वा मित्र मित्रा वा मित्र अमित्रजिन्मित्रजिदोजसा सयत् अम्, अमित्रजिन्मित्रजिदोजसासयत् अमित्रजिन्मित्रजिदोजसायसयत् विचारदृक्चारदृगप्यवर्तत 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 प्रतीपभूपैः इव किं ततः भिया विरुद्धधर्मैः अपि नाम भेद भेतृतो भेतृता भेतृता उज्झिता वा उज्झिता भेदता उज्झिता अमित्र अमित्रजित् अमित्रजित् मित्रजित् ओजसा सह यत् अम, विचारदृक् चार आरदृक् अप् चारदृक् चारदृक् अप्यवर्तत अपि अवर्तत अपि अवर्तत अत्र क्रियापदमस्ति अवर्तत आम्, अ, अत्र सः ततः अपि अवर्तत अ, न सर्वं ओजसा मित्रजित् अमित्रजित् विचारदृक् चारदृगप्यवर्तत सः यत् सः सः ओजसा यत् मित्रजित् अमित्रजित् विचारदृक् चारदृगपि अवर्तत अमित्रजित् मित्रजित् यत् सः ओज यत् यत् सः सः ओजसा ओजसा मित्रजित् ओजसा मित्रजित् अमित्रजित् विचारदृक् विचारदृक् चारदृक् अपि अपि अवर्तत हम्म। उज्झिता किम् उज्झिता किम् का उज्झिता भिया वा का भेतृता उज्झिता भेतृता उज्झिता अस्तु हम्म। कया भिया कस्मात् ततः ततः हम्म। कैः भिया उज्झिता विरुद्धधर्मैः प्रतिभूपैः विरुद्धधर्मैः भेतृता उज्झिता किम् इव कैः इव विरुद्धधर्मैः प्रतिभूपैः इव प्रतीपभूपैः इव प्रतीपभूपैः तैः इव इव विरुद्धधर्मैः ततः भिया भेतृता उज्झिता किम् यत् सः ओजसा मित्रजित् अमित्रजित् विचारदृक् चारदृगप्यवर्तत अस्तु
प्रतीप भूपैः इव। प्रतीपभूपैः इव हम्म, विरुद्धधर्मैः हम्म। आ, ततः ततः भिया ततः भिया आम, भेतृता भेतृता उज्झिता किम्। भेतृता उज्झिता किम् यत् आ, यत् सः ओजसा आ, मित्रं मित्रजित् मित्रजित् अमित्रजित् विचारदृक् चारदृक् अपि अपि अवर्तत। अवर्तत। हम्म, नाम अ, तर्हि अस्य प्रभावं वर्णयति अस्मिन् श्लोके। हम्म, प्रतीपभूपैः नाम प्रतीपः नाम प्रतिकूलाः इत्यर्थः। प्रतिकूलाः भूपाः नाम किं शत्रवः। नाम हम्म, शत्रुराजानः राजाः अथवा शत्रुराजाः यथा वा परस्परं विरुद्धाः भवन्ति खलु। विरोधः नाम किम्। कान्फ्लिक्ट्। असमाधानप्रतिरण्यं नाम एकस्मिन् देशे द्वौ न वर्तेते चेत् विरोधः। हम्म, एकस्मिन् देशे द्वयोः यदि अवस्थानं न सम्भवति तदा विरोधः इति खलु उच्यते। आमाम्। हा? तर्हि केचन धर्माः विरुद्धाः भवन्ति। हा? अ, अ, यथा अत्र मित्रजित्वम् अमित्रजित्वं चारदृक्त्वं विचारदृक्त्वं नाम यः मित्रजित् भवति सः अमित्रजिदपि भवेत् इति नियमः नास्ति। नाम मित्रजित् नाम किं। मित्रैः नाम किं न न मित्रजित्वं प्रकृते कथं। मित्रः मित्रः नाम किं सूर्यः। हम्म, ओजसा मित्रजितयं नलः। नाम ओजसा नाम स्वतेजसा नाम सूर्यः हम्म, इव सः प्रभावशाली आसीत् प्रकाशितः। तद्वदेव अमित्रजिदपि भवति। अमित्राणि नाम कानि। शत्रूणि शत्रवः। शत्रूणां जिदपि भवति अयम्। अस्तु। तर्हि मित्रजित्वम् अमित्रजित्वं द्वयमपि विरुद्धधर्मौ वस्तुगत्या द्वौ अपि। हम्म, एवमेव विचारदृक् चारदृक्। विचारदृक् नाम विचारेण सः पश्यति सर्वं। विचारं कृत्वा पश्यति। चारैः अपि पश्यति यतः किं राजानः चारचक्षुषः। तर्हि चारः चार इत्युक्ते अत्र तदेव गूढाचारी इति वा? स्पै अदे गूढाचारी गूढाचारिणः ते एव खलु अस्य चक्षुंषि भवन्ति। हा? आम्। चारदृगपि भवति विचारदृगपि भवति। चार विचार इति वस्तुगत्या अनयोः मध्ये विरोधः अस्ति खलु। आम्। नाम चारदृक्त्वं यत्र भवेत् तत्र विचारदृक्त्वं न भवेदिति न। किन्तु पश्यतु मित्र अमित्र इत्यनयोः मध्ये विरोधः। यत् न आम्। मित्रं तदमित्रम्। आम्। चार विचार नाम शब्दाः स्वीकुर्मश्चेत् तेषां परस्परविरुद्धधर्मबोधकत्वमस्ति इति अस्ति। हा? विरुद्धधर्माः अस्मिन् सन्ति। कथं सन्ति इत्युक्तौ यद्यपि ते विरुद्ध नाम शत्रुराजानः इव विरुद्धधर्माः प्रतीपभूपैः इव विरुद्धधर्मैः। विरुद्धधर्माः के इमे धर्माः। मित्रजित्वम् अमित्रजित्वं चारदृक्त्वं विचारदृक्त्वम् इति विरुद्धधर्मैः अपि स्वस्य भेतृता उज्झिता नाम धर्मैः इति कर्ता। विरुद्धधर्माः स्वस्य यत् भेतृत्वमस्ति नाम विरोधः यः अस्ति भेतृत्वं नाम विरोधः हम्म, तत् उज्झिता किम्। तत् त्यक्तं वा एतैः धर्मैः त्यक्तं वा स्वस्य यः भेदः अस्ति विरोधः अस्ति तत् किं तैः त्यक्तं वा। किमर्थं ततः भिया नलात् नलस्य भयवशात्। हम्म, नलस्य नले विद्यमानभयवशात् अथवा नलवशाद् यद् भयं तद्वशात् इमे विरुद्धधर्माः किं स्वस्य भेदकत्वं त्यक्तं वा किम्।
इति भाति। किमर्थं भाति इत्युक्तौ यतः अयम् ओजसा मित्रजित्, स्वस्य तेजसा अयं मित्रजित् भवति, अमित्रजिदपि भवति, शत्रुजयः भवति, एवं विचारदृग् भवति, चारदृगपि भवति। यत् नाम हम्म। यतः, यस्मात् कारणात्। किमर्थम् इति चेत् सः नलः यः अस्ति, सः मित्र ओजसा मित्रजित्, अमित्रजित्, विचारदृक्, चारदृगप्यपि वा वर्तत। इदं कथं सम्भवति इत्युक्तौ एतेषां धर्माणां यत् परस्परं विरोधः अस्ति, सः विरोधः तैः धर्मैः त्यक्तः इति भाति। नले भयवशात् विरुद्धधर्माः स्वस्य स्वभावं त्यक्तवन्तः इति भाति। किमर्थम् इति इत्युक्ते चेत् अस्मिन् विरुद्धधर्माः इत्युक्ते भय मित्रजित्वम् अमित्रजित्वम् इदं सर्वं विरुद्धधर्माः खलु। आमाम् ఇత్యుక్తే అంటే తెలుగులో చెప్పాలంటే ఈ విరుద్ధ ధర్మాలు నలుడిని చూస్తే భయపడుతున్నాయని ఆ అర్థమా? అంటే ఇప్పుడు విరుద్ధ ఆ, ధర్మాలు అంటే ఏంటి? ఒకటి ఉన్న చోట రెండోది ఉండదు. అవునవును. అంటే ఆ, రెండు కలిపి ఒక చోట ఉండవు. అవి ఉమ్, విరుద్ధ ధర్మం అంటే అది కదా దానికి అర్థము. ఆ విరుద్ధ అంటే ఒక చోట ఉండకపోవటం అనే ఒక స్వభావం వాటికి ఏదైతే ఉన్నదో, అవి ఆ స్వభావాన్ని వదిలేసుకున్నాయేమో. ఉమ్, ఉజ్జిత. ఉమ్, బుద్ధిత అవి వదిలేసుకున్నాయేమో. ఎందుకు అని అంటే రెండు కలిపి ఒక చోట ఉంటున్నాయి. ఉమ్, नाम इदं यथा स्वभावतया यत्र जलं भवति तत्र वह्निर्न भवति इति स्थितिः। ఆమాం तर्हि स्वभावः नाम किं? यत्र जलमस्ति तत्र वह्निर्नास्ति, यत्र वह्निरस्ति तत्र जलं नास्ति इति तेषां स्वभावः। तं అత్ర स्वभावं त्यक्तवन्तः इति भाति। यतः द्वयमपि एकत्र एव दृश्यते। ఉమ్, तद्वत् అత్ర భేతృత ఇత్యస్య పదస్య అర్థः नेतृता कः नाम किं? भवति? स्वाश्रयभेदकत्वं नाम ఆ, विरोधधर्मः विरो नाम विरुद्धधर्माः किं कुर्वन्ति? स्वस्य धर्मः नाम किम्? एकस्मिन् विद्यमानः किं विशेषः खलु, गुणः, ఆం गुण इव भाति। అంటే इट्स् एन् आट्रिब्यूट्। धर्मः नाम ఆమాం आट्रिब्यूट्। तर्हि तस्य आश्रयः किञ्चित् भवति। ఉమ్, तर्हि आश्रयम् अन्यस्मात् आश्रयात् भेदं प्रापयति। यथा इदानीं शीतस्पर्शः अस्ति। ఉమ్, शीतस्पर्शः कुत्र अस्ति? जले अस्ति। उष्णस्पर्शः कुत्र अस्ति? वह्नौ अस्ति। इदानीं शीतस्पर्शः इत्ययं गुणः यः अस्ति, सः जलं भिनत्ति। कस्मात्? भेदं नाम सम्पादयति, वह्निना भेदं सम्पादयति। అవగతం. एवमेव उष्णस्पर्शः जलेन सह वह्नेः भेदं सम्पादयति। इति भेतृत्वं नाम भेदजनकत्वं, అవగతం అవగతం. भेतृत्वं। तर्हि ఉమ్, विरुद्धधर्माः स्व आश्रयस्य भेदं जनयन्ति, स्व ఉమ్, आश्रयस्य अन्यस्मात् पदार्थात् भेदं जनयन्ति। అవగతం. अयं यः स्वभावः विरुद्धधर्माणां, सः स्वभावः तैः त्यक्तः एव भाति। किमर्थम्? अस्मिन् भयवशात्। ఉమ్, न अत्र उत्प्रेक्षा ऑब्वियसली। नाम ते धर्माः प्रायः तेषां स्वभावं त्यक्तवन्तः एव भाति। तस्य प्रभावस्तादृशः। हम्म? नाम इदम् అవగతం. इदं कथं भवति इत्युक्तौ वह्निः किं शीतः इव, स्वभाववशात् शीतः इव भाति। किमर्थम् इत्युक्तौ तस्मिन् भयवशात् स्वस्य ఉమ్, यत् किं विरुद्धधर्मत्वं यदस्ति, उष्णस्पर्शः यत्र भवेत् तत्र शीतस्पर्शः न भवेदिति, तं विरोधं परित्यज्य सः वह्नौ एव तिष्ठति इव भाति इति वत् ఉమ్, अत्र అవగతం. उच्यते। हम्म। ఆ, प्रतीपभूपैः हम्म। प्रतीपभूपः प्रथमं प्रतीपाश्च ते भूपाः, अत्र कर्मधारयः। प्रतीपाश्च ते भूपाः प्रतीपभूपाः वि- विरुद्धाश्च ते धर्माः विरुद्धधर्माः तत्रापि कर्मधारयः एव हेतुत्वमुज्झिता उम्, अमित्राणि अमित्रजित् जयतीति अमित्रजित्, अमित्राणि जयति इति अमित्रजित् मित्रं अत्र जयतीति मित्रजित्। मित्रं जयति इति मित्रजित् अत्र विचारः मित्रः इत्युक्ते अत्र सूर्यः सूर्यः, अन्यत्र स्नेहितः शत्रुः। इति
आ, शत्रुः। आ, विचारेण पश्यतीति विचारदृक्। चारेण पश्यति इति विचारदृक् चारैः चारैः पश्यति इति चारदृक्। चारदृक् चारैः पश्यति इति चारदृक् एकवारं श्लोकम्। प्रतीपभूपैरिव किं ततोऽभिया विरुद्धधर्मैरपि अभेत्रुतोज्झिता अमित्रजिन् अमित्रजिन्मित्रजितो जिद् अमित्रजिन्मित्रजिदोदसा ओजसा सयत्। आ, अमित्रजिन्मित्रजिदोजसासयत् विचारदृक्चारदृगप्यवर्तत विचारदृक्चारदृगप्यवर्तत